अथ श्री उमामहेश्वरस्तोत्रम्। श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां ये नारायणयार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां ये नारायणयार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुवन्द्रसुपूजिताभ्यां विभूतिपाटिलविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखये अभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् आशेषलौकिकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् आशेषलौकिकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अशुभापहाभ्याम् आशेषलौकिकविशेषताभ्याम् आकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्याम् अशुभापहाभ्याम् आशेष लौकिक विशेषताभ्याम् आकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां रतवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्याम् आकाशशङ्काभमुखम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां रतवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्याम् आकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमो शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्जनाब्दोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां विषमेषणाभ्यां बिल्वच्छादामल्लिकदामभृदाभ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां विषमोक्षणाभ्यां बिल्वच्छदामल्लिकदामभृदाभ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्यां नमस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्यां नमस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्यां पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवं लोकमेति। स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। इति श्री आद्य शङ्कराचार्यकृत उमामहेश्वरस्तोत्रं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।